कल्पयन्ना चतुर्खेण हविखा देवाज्ञमतन्वत प्रसन्तोष्याशीधाज्यङ्ग्रेग्मिद्मः सरद्धवे सप्तास्यास्मन् सन्परिधे स्त्रीः सप्तसमिधः कृताः देवाद्यन्तन्वाना अवदन् पूर्वं वसुम् जितेन्द्रमयजन्त देवास्तानि धर्माणि प्रथमान्याशन्नते हनागं महिमानः सन्तिर्पूर्वे साध्याः सन्ति देवाः अद्भ्यः संहृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभिद्रूपमेति तन्मर्तस्य देवतमाजानमग्रे भेदाहमेतं पुरुषं महन्तमाद्यवर्णं तमसः परस्तात् तमेव विदित्वा मृतिमेति नान्या पन्था विदिते जनाय प्रजापतिश्चिरतिगर्भे अन्तर्जायमानो बहुधा विजायते तस्योनिं प्रविशन्ति धीरा तस्मिन् हतस्तु भुवनानि विश्वा यो देवेभ्यो आदपतियो देवानां पुरोहितः पूर्वो यो देवेभ्यो नमो जातो नमो रुचाय ब्राह्मणे रुचं ब्रह्मण्यनियन्त्यो देवा अग्रे तद्ब्रुवन्ना स्वैवं ब्राह्मणो विदितस्य देवा असन्वसे श्रीश्चते लक्ष्मी च पत्न्यां बहो रात्रे पार्श्वे नक्षत्राणि रूपमशिनो व्याप्तं मा ईशन्निखाड़ा मुम्मैखाड़ा सर्वलोकं मैखाड़ा हरिः ओम्।